गंगालहरी श्लोक क्रमांक 31 ते 36। श्ववृत्तिव्यासंगो नियतमथमिथ्या प्रलपनं कुतर्केष्वभ्यास सततपरपैशून्यमननम् अपि श्रावं मम तु पुनरेवं गुणगुणान् ऋते त्वक्तो नामं क्षणमपि निरीक्षेत वदनं विशालाभ्यामाभ्यां किमिह नयनाभ्यां खलु फलं नयाभ्यामालीढा परमरमणीया तव तनुः अयं ह्यन्यक्कारो जननि मनुजस्य श्रवणयो ययोर्नान्तर्यातस्तव लहरीलीला कलकलः विमानैः स्वच्छन्दं सुरपुरमयन्ते सुकृतिनः पतन्ति द्राक्पापा जननि नरकान्तः परवशाः विभागोऽयं तस्मिन् शुभमयममूर्तो जनपदे न यत्र त्वं लीला दलितमनुजाशेषकलुषा अपि घ्नन्तो विप्रा न विरतमुशन्तो गुरुसतिः पिबन्तो मैरेयं पुनरपहरन्तश्च कनकं विहाय त्वय्यन्ते तनुमतनुदानाद्वरजुषा मुपर्यम्बक्रीडन् त्यखिलसुरसम्भावितपदाः अलभ्यं सौरभ्यं हरति नियतं यः सुमनसां क्षणादेव प्राणानपि विरहशस्त्रक्षतभृतां त्वदीयानां लीला चलितलहरीणां व्यतिकरात् पुनीते सोऽपिद्रा गहः पवमानस्त्रिभुवनं कियन्तः सन्तेके नियतमिह लोकार्थघटकाः परे पूतात्मानः कति च परलोकप्रणयिनः सुखं शेते मातस्तव खलु कृपातः पुनरयं जगन्नाथ शश्वत् त्वयि विहितलोकद्वयभरः।